समर्पयामि एकदन्तं चतुरहस्रं पाशवप्रहदारिणम् अथञ्चवरदं मस्तैर्विप्राणं मोषकद्वयं रक्तं लम्बोदरं शूर्पणकं रक्तमासनं रक्तगन्धान् रक्ताङ्गं रक्तपुष्पैर्पूरितं भक्ताङ्गं निरन्तरं जगत्कारणोचितम् आविर्भूतं च सृष्ट्यादो विकृतये पृषात्परम् एवं जायन्त्यो नित्यं संयोगे योगिनां वरः नमो प्रातपतये नमो गणपतये नमो प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः वज्रं धरणे विश्वनियामदेवाः वज्रं वस्त्रेवाख्यबलजयत्राः स्तरैरङ्गैः सुष्टुवागुंसत्तनोभिः विषेम देवहितं विदायुः स्वस्तिन इन्द्रो वृद्धस्रवाः स्वस्तिन पूषा विश्ववेदाः स्वस्तिनस्तार्क्ष्यो हरिष्टनेमिः स्वस्तिनो बृहस्पतये ददातु ॐ शान्ति शान्ति शान्तिः ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वे सर्वं गर्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं अतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अथर्वमिदं मे गोपाय असमन्नमिहायुधे अवज्ञायोऽसि कथनो शिग्रश्च पशो मे गोपाय त्रिपादो ये च दुष्पतः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवे नारायणे नमोऽस्तु ते अवाय सर्वदेवताभ्यो नमः आनन्दरपुरहीराजनं सन्दर्शयामि हीराजनापूर्वक नमस्काराणि समर्पयामि समस्त पापक्षेत्र श्रीविष्णुपादोदकं पावनं कामयावीन्द्रेतापो वै भेषजम् भेषजम् देवास्मै करोतिः सर्वमायुरेति अभिचरग्भुश्चिन्वीताः वज्रो वा आपः श्रुतये वेदम् स्वर्गकामश्चिन्वीता अकालमुच्चरणम् सर्वव्याधिनिवारणम् समस्त